अस्य श्रीशुक्रकवचस्तोत्रमहामन्त्रस्य भरद्वाज ऋषिः अनुष्टुप् छन्दः शुक्रो देवता अं बीजं गं शक्तिः वं कीलकम् मम शुक्रग्रहप्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानम् मृणालकुन्देन्दुपयोजसुप्रभं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। अथ शुक्रकवचम्। शिरो मे भार्गवः पातु, फालं पातु ग्रहाधिपः, नेत्रे दैत्यगुरुः पातु, श्रोत्रे मे चन्दनद्युतिः, पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः, वचनं चोशनः पातु, कण्ठं श्रीकण्ठभक्तिमान्, भुजौ तेजोनिधिः पातु, कुक्षिं पातु मनोव्रजः, नाभिं भृगुसुतः पातु, मध्यं पातु महीप्रियः, कटिं मे पातु विश्वात्मा, ऊरू मे सुरपूजितः, जानुं जाड्यहरः पातु, जङ्घे ज्ञानवताम्बरः, गुल्भौ गुणनिधिः पातु, पातु पादौ वरम्बरः, सर्वाण्यङ्गानि मे पातु, स्वर्णमाला परिष्कृतः। फलश्रुतिः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः, न तस्य जायते पीडा भार्गवश्च प्रसादतः। इति श्रीब्रह्माण्डपुराणे श्रीशुक्रकवचं सम्पूर्णम्।